दिवसा सन्ध्यास्तथा रात्रयो सर्वे स्थावरजङ्गमां प्रतिदिनं कुर्वन्तु ते मङ्गलम्। ॐ कुर्वन्तु ते मङ्गलम्, कुर्वन्तु ते मङ्गलम्, कुर्वन्तु ते मङ्गलम्। कुश जलबन्धैकतं गृहीत्वा कुश जल भद्रवती च नर्मदा सा चन्द्रभागा पवना तु समाधि कुर्वन्तु मे पूर्णमनोरथं सदा। केदारपम्पा सरसी च नैमिषं कुर्वन्तु मे पूर्णमनोरथं सदा। ॐ औं द्वादशकलात्मने सूर्यमण्डलाय नमः। मौं दशकलात्मने सदा। ॐ अपवित्रो पवित्रो वा, ॐ अपवित्रो पवित्रो वा। वामदेव ऋषि, ॐ भटो भैरव वामदेव, ॐ भटो भैरव वामदेव ऋषि। अनुष्टुप् छन्द श्री कुशवटुग्रहणे विनियोग। जायतं नास्ति दुर्गते पञ्च। ॐ हि चन्ने केखिलं जगत परिपालयत्रे दुर्गे विपन्न संकट संहन्त्रे हे रक्तबीजधनुजैक विनाशयतो हे चण्डमुण्ड सुरशत्रु विनाशकेतो। ॐ सर्वमङ्गलमङ्गल्यं वरण्यं वरदं शुभं नारायण नमस्कृतं सर्वकर्माणि कारयेत्। अभिप्रेतार्थसिद्धार्थं पूजते च सुरासुरौ सर्वविघ्न विनाशाय गणाधिपतये नमो नमः। ॐ गणानां त्वा गणपते हवामहे प्रियाणां त्वा प्रिय।